नमस्कारः मित्राणि, संस्कृतसप्ताहस्य शुभाशयाः। भारतीयैकतासाधकं संस्कृतं, भारतीयत्वसम्पादकं संस्कृतं, ज्ञानपुञ्जप्रभादर्शकं संस्कृतं, सर्वदानन्दसन्दोहदं संस्कृतम्। अयं श्लोकः वासुदेवशास्त्रीद्विवेदीमहोदयस्य संस्कृतगौरवगानम् इति पद्यभागात् स्वीकृतः अस्ति। संस्कृतभाषा भारतीयानाम् ऐक्यं साधयति, भारतीयत्वं प्रतिपादयति, भारतीयत्वं दर्शयति, भारतीयज्ञानपुञ्ज ज्ञानसमूहस्य प्रभां जनयति, सर्वदा आनन्दस्य परम्परामेव जनयति इति अर्थः। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।